नमस्सर्वेभ्यः। भाषापाकः तृतीयः इत्यस्य अद्य त्रयोदशः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः तृतीयः इत्यत्र सुबन्तचिन्तनम् इत्यस्य अध्ययनं पूर्वमेव समाप्तं। विभक्तिचिन्तनम् इति द्वितीयं प्रकरणम् अधीयमानम् अस्ति। तत्र केवलम् अन्ते विद्यमानाः 6 अध्यायाः अवशिष्टाः। अद्यतनपाठे त्रयाणाम् अध्यायानां पठनम्, अग्रिमपाठे अवशिष्टानां त्रयाणाम् अध्यायानां पठनम् इति कृत्वा द्वयोः वर्गयोः विभक्तिचिन्तनम् इत्यस्य अध्ययनं समापयामः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 49-अधिक-200तमः पाठः इक्ष्वाकुः तथा ऐक्ष्वाकः इति द्वयोः शब्दयोः विषये किञ्चित् प्रतिपादयति। वस्तुतः अयं विषयः अस्माभिः पूर्वमपि एकस्मिन् स्थले कौरवः इत्यस्य शब्दस्य अध्ययनसमये दृष्टः, अतः अत्र नूतनं किमपि नास्ति। तत्र इक्ष्वाकुः इति राज्ञः नाम, कश्चन राजा आसीत्, इक्ष्वाकुः इति तस्य नाम। इक्ष्वाकुः इति शब्दस्य कः विशेषः इति चेत् जनपदस्य इत्युक्ते राज्यं तस्य अपि नाम इक्ष्वाकुः इत्येव। So in those days it was a tradition that the name of the kingdom and the name of the king used to be same at many places. So Kuru iti udaharanamasti, Panchal iti udaharanamasti, अनेनैव प्रकारेण इक्ष्वाकु इति अन्यद् उदाहरणं जनपदस्य नामरूपेण अपि प्रयुज्यते। अस्यां स्थितौ इक्ष्वाकोः अपत्यम् इत्यस्मिन् अर्थे, इदानीम् अपत्यम् इति अस्ति, तत्र जनपदस्य अपत्यम् इति अर्थः न भवति, इक्ष्वाकुराज्ञः अपत्यम् इत्येव अर्थः। इक्ष्वाकोः अपत्यम् इत्यस्मिन् अर्थे इक्ष्वाकु शब्दात् अञ् इति विशिष्टः प्रत्ययः विधीयते। We have already discussed this particular special section. जनपद शब्दात् क्षत्रियाद् अञ् इत्युक्ते तादृशाः शब्दाः which are overloaded, क्षत्रियस्य अपि नाम जनपदस्य अपि नाम, एतादृशं द्वौ अर्थौ येन शब्देन उच्येते तादृशात् शब्दात् अपत्यार्थे अञ् इति प्रत्ययः विधीयते। अतः जनपद शब्दात् क्षत्रियाद् अञ् इति सूत्रेण इक्ष्वाकु इति शब्दात् अञ् प्रत्यये कृते ऐक्ष्वाक, अत्र प्रोजेनी, अपत्यम् इत्युक्ते साक्षात् अपत्यम् इत्येव आवश्यकमिति न, प्रोजेनी डिसेंडेंट्स इति अर्थः। ऐक्ष्वाक इति शब्दः अत्र सिद्ध्यति। अयं शब्दः कथं सिद्ध्यति इत्यत्रापि कश्चन विशेषः अस्ति। वस्तुतस्तु उकारान्त शब्दात् यत्र अ इति तद्धितप्रत्ययः विधीयते तत्र सर्वत्र गुणः भवति। उपगु इत्यस्य औपगवः इति भवति। अतः अत्र इक्ष्वाकु इत्यत्र अञ् इति प्रत्यये कृते ऐक्ष्वाकव इति वस्तुतः भवेत्। परन्तु तत्र षष्ठाध्याये चतुर्थे पादे पाणिनिना एकस्मिन् सूत्रे बहूनां शब्दानां निपातनं कृतम् अस्ति। दाण्डिनायन, हास्तिनायन, आथर्वणिक एंड सो ऑन, तत्र ऐक्ष्वाक इति शब्दः तत्र निपात्यते। अस्मिन् सन्दर्भे स्पष्टीकरणमपि दत्तमस्ति। इक्ष्वाकोः अपत्यम्, so all this is typing mistake, इक्ष्वाकोः अपत्यम् जनपद शब्दाद् क्षत्रियाद् अञ् इति अञ् प्रत्यये कृते उकारस्य लोपः निपात्यते। इक्ष्वाकु इत्यत्र उकारलोपे कृते इक्ष्वाक आदिवृद्धिं कृत्वा ऐक्ष्वाक, तत्र अकारः ऐक्ष्वाक इति सम्पूर्णः शब्दः सिद्ध्यति। और गुणः इत्यनेन प्राप्तस्य गुणस्य अत्र निषेधं कृत्वा निपातनम् ऐक्ष्वाक इति शब्दस्य कृतं वर्तते। इदानीम् अस्य ऐक्ष्वाक इति शब्दे विद्यमानस्य अञ् इति प्रत्ययस्य
तद्राज इति संज्ञा भवति इति अपि अस्माभिः पूर्वस्मिन् वर्गे दृष्टम्. So this section which appears towards the end of the अपत्याधिकार, चतुर्थाध्यायस्य प्रथमे पादे आदौ अपत्याधिकारः अस्ति. It starts with 4192 तस्यापत्यम्. तस्य अपत्यम् इत्यस्मिन् अर्थे एते सर्वेपि प्रत्ययाः भिन्नेषु सूत्रेषु भिन्नेषु सन्दर्भेषु उक्ताः वर्तन्ते. Towards the end of this apatyadhikara, the tadraja samyaka pratyayas are taught. जनपद शब्दात् क्षत्रियाद् अय साल्वेय गान्धारिभ्यां च अनेन प्रकारेण अत्र एतेषु सर्वेषु अपि सूत्रेषु तद्राज सम्यक प्रत्ययाः सन्ति. Immediately in 41174 he defines them. ते इत्युक्ते एते सर्वे प्रत्ययाः, ते तद्राजाः. अतः अत्र उक्तः अय इति प्रत्ययः, द नॉट द वर्ड बट द प्रत्यय, अय इति प्रत्ययः तद्राज सम्यकः भवति. अतः ऐक्ष्वाक इति शब्दः तद्राज प्रत्ययान्त शब्दः अस्ति. यस्य अन्ते तद्राज प्रत्ययः सः तद्राज प्रत्ययान्त शब्दः. ऐक्ष्वाक इति तद्राज प्रत्ययान्त शब्दः अस्ति. तद्राज प्रत्ययान्त शब्दानां विशेषः अपि अस्माभिः पूर्वं दृष्टः. तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति सूत्रेण केवलं बहुवचनस्य प्रक्रियायां तद्राज प्रत्ययस्य लोपः भवति. So the original word is aikshvaka. It is being written as ikshvaku plus anya. Tadanantaram prathama bahuvachanasya jas pratyayah. Asyam sthitau the anya pratyaya is removed. Kevalam bahuvachanasya prakriyayam anya ityasya pratyasya lope krute ikshvaku plus jas. By normal sadhu word, how it becomes a sadhavah, अनेनैव प्रकारेण इक्ष्वाकवः इति भवति. अतः अत्र ऐक्ष्वाक शब्दस्य रूपाणि विशिष्टानि सन्ति. ऐक्ष्वाकः, ऐक्ष्वाकौ, इक्ष्वाकवः, ऐक्ष्वाकम्, ऐक्ष्वाकौ, टाइपिंग मिस्टेक, इक्ष्वाकून्. अनेन प्रकारेण सर्वत्र बहुवचनस्य रूपेषु मूलशब्दवत् इत्युक्ते इक्ष्वाकु शब्दवत् रूपाणि भवन्ति. अतः अत्र षष्ठी बहुवचने अपि इक्ष्वाकुणाम् इति शब्दः प्रयुक्तः दृश्यते. रघुवंशे अपि कालिदासेन अस्यैव प्रयोगः कृतः अस्ति. रघुवंशस्य प्रथमे सर्गे एव तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः. वस्तुतः इक्ष्वाकु तु एकः एव राजा. अतः तत्र इक्ष्वाकुणाम् इति बहुवचनं कथं संगच्छते इति प्रश्ने कृते अत्र इक्ष्वाकुणाम् इति शब्दः इक्ष्वाकु शब्दस्य बहुवचनं नास्ति एव, अपितु ऐक्ष्वाक इति शब्दस्य बहुवचनमस्ति. इक्ष्वाकोः अपत्यम् इत्युक्ते डिसेंडेंट ऐक्ष्वाकः, सः एकः ऐक्ष्वाकः, ते बहवः इक्ष्वाकवः, तेषाम्. अतः इक्ष्वाकु वंशीयानाम् इति अत्र आशयः वर्तते. अनेन प्रकारेण अत्र इक्ष्वाकुणाम् इति शब्दः ऐक्ष्वाक इति शब्दस्य षष्ठी बहुवचनमस्ति. इदानीं यथा अस्माभिः पूर्वं दृष्टम्, इक्ष्वाकु इति शब्दः यथा राज्ञः नामरूपेण प्रयुज्यते तथैव जनपदस्य नामरूपेण अपि प्रयुज्यते. अतः तत्र जनपदस्य सन्दर्भेण अपि तद्धितप्रत्ययाः अवश्यं भवितुम् अर्हन्ति. अतः इक्ष्वाकु इति शब्दः यदा जनपदस्य रूपेण प्रयुज्यते तदा तत्र जनपदे भवः, तत्र भवः इत्यस्मिन् अर्थे कोपधाद् अण इति सूत्रेण अण प्रत्ययः भवति. कोपधाद् अण यस्य शब्दस्य उपधायां ककारः अस्ति तादृशात् शब्दात् तत्र भवः, it exists there, and not just tatra bhavah but many other shaishika arthas. Tatra jatah, tasya idam, tatah agatah, tatra bhavah, eteshu sarveshu api shaishikeshu artheshu कोपधाद् अण इति सूत्रेण अण इति प्रत्ययः भवति. अतः इक्ष्वाकु प्लस अण
इत्यत्रापि ऐक्ष्वाक इत्येव निपात्यते। यदि तत् सूत्रं दाण्डिनायन हास्तिनायन एंड सो ऑन, यदि तत् सूत्रं न स्यात् तर्हि ऐक्ष्वाकव इति शब्दः अभविष्यत्। परन्तु अत्र अनेन सूत्रेण ऐक्ष्वाक इति शब्दः निपात्यते। तत्र प्रत्ययः दत्तः नास्ति, अतः अण्य प्रत्ययः भवेत् अण प्रत्ययः भवेत्, ऐक्ष्वाक इत्येव शब्दः निपात्यते। इक्ष्वाकुषु जातः, इक्ष्वाकुषु भवः, इक्ष्वाकुभ्यः आगतः सः ऐक्ष्वाकः। अत्र इदं वाक्यं द्रष्टव्यम्। इक्ष्वाकुषु जातः। हियर इक्ष्वाकु इति जनपदस्य नाम अस्ति। जनपदस्य नामवाचकः शब्दः सामान्यरूपेण नित्यं बहुवचने प्रयुज्यते। सो यू डोंट से कुरौ, यू से कुरुषु। कुरु इति यत्र जनपदस्य राज्यस्य नामरूपेण प्रयुज्यते, तत्र जनपदस्य नामरूपेण प्रयुक्ताः शब्दाः बहुवचने एव भवन्ति इति तत्र भाषायाः सामान्यः नियमः, कन्वेन्शन अस्ति। देयर इज नो सूत्र और एनीथिंग। पंचालेषु इति उच्यते, कुरुषु इति उच्यते, मगधेषु इति उच्यते। इन द सेम वे इक्ष्वाकुषु जातः सः ऐक्ष्वाकः। इदानीं किमस्ति, अत्रापि ऐक्ष्वाकः इति शब्दः पूर्वम् अपि अस्माभिः ऐक्ष्वाकः इति शब्दः दृष्टः, परन्तु तत्र उभयोः शब्दयोः मध्ये भेदः वर्तते। अत्र पूर्वं दृष्टः ऐक्ष्वाकः इति शब्दः अञ प्रत्ययान्तः अस्ति, अत्र विद्यमानः ऐक्ष्वाकः इति शब्दः अण प्रत्ययान्तः अस्ति। अञ प्रत्ययान्त शब्दः तद्राजसंज्ञक प्रत्ययान्तः, तत्र अञ प्रत्ययस्य तद्राजसंज्ञा भवति, अत्र अण प्रत्ययस्य तद्राजसंज्ञा न भवति। अतः बहुवचनस्य रूपेषु भेदः दृश्यते। एकवचनस्य द्विवचनस्य रूपं समानं, परन्तु बहुवचनस्य रूपे तद्राज प्रत्ययस्य लुक् भवति, अत्र अस्य प्रत्ययस्य लुक् न भवति। अतः अस्य ऐक्ष्वाक इति शब्दस्य रूपाणि तु रामशब्दसदृशानि एव। ऐक्ष्वाकः, ऐक्ष्वाकौ, ऐक्ष्वाकाः, ऐक्ष्वाकम्, ऐक्ष्वाकौ, ऐक्ष्वाकान् अनेन प्रकारेण भवन्ति। अनेन प्रकारेण अत्र ऐक्ष्वाक इति अण्डन्तशब्दस्य बहुवचनस्य रूपाणि भिद्यन्ते, अन्यानि रूपाणि तु अञ प्रत्ययान्तशब्दसदृशानि एव भवन्ति। अत्र ऐक्ष्वाकेषु च मैथिलेषु च फलन्त्यस्माकमद्याशिषः। अत्र ऐक्ष्वाकेषु इति बहुवचने अणप्रत्ययान्तशब्दः अस्ति, अतः तत्र प्रत्ययलोपं कृत्वा रूपं न सिद्ध्यति। अयमेव सर्वः विषयः तत्त्वबोधिन्याम् अपि उक्तः वर्तते। दाण्डिनायन हस्तिनायन अस्मिन् सूत्रे अत्र ऐक्ष्वाक इति शब्दस्य निपातनं दत्तमस्ति। तस्य सन्दर्भेण अत्र तत्त्वबोधिन्याम् अयं विषयः उच्यते। वेरी सिंपल पैराग्राफ टू अंडरस्टैंड। इक्ष्वाकोः अपत्यम् ऐक्ष्वाकः, जनपद शब्दात् क्षत्रियाद् अञ, तत्र इक्ष्वाकु इति शब्दस्य उकारलोपः निपातनाद् भवति। देन ही गोes to the second version, कोपधाद् अण। इक्ष्वाकुषु इत्युक्ते जनपदेषु भवः ऐक्ष्वाकः, सः अपि ऐक्ष्वाकः इति शब्दः कोपधाद् अण इति सूत्रेण तत्र अण प्रत्ययः विधीयते। अत्रापि उलोपः निपातनादेव। In both cases is the same sutra. And then he gives the reason. He says anya anantayoho dvayoho api ekashrutya पाठात्। अत्र ऐक्ष्वाक इति उक्तः शब्दः अनन्तस्य अपि ग्रहणं करोति, अयन्तस्य अपि ग्रहणं करोति। अतः अञ अनन्तयोः द्वयोः अपि एकश्रुत्या, एकश्रुत्या सिंगल इंस्टेंस, एकश्रुत्या पाठात् तादृशं तत्र भेदः न कर्तुं शक्यते। अतः अत्र द्वयोः अपि ग्रहणं भवति। रूपेषु तु भेदः अस्ति। कुत्र भेदः अस्ति? एकवचने द्विवचने वा भेदो न वर्तते, परन्तु बहुवचने भेदः अवश्यं वर्तते। बहुत्वे तु, बहुवचने तु अयः तद्राजत्वात् लुक, अणः न लुक। So all this is षष्ठी एकवचनम।
ऐ इत्यस्य अयः, अण् इत्यस्य अणः, षष्ठी एकवचनम्। अयः इत्युक्ते ऐ प्रत्ययस्य तद्राजत्वात् लुक, अण् प्रत्ययस्य न लुक इति विशेषः। तथा च रघुः, प्रत्येकं शब्दं स्वीकृत्य एकमेकम् उदाहरणं दत्तमस्ति। रघुवंशे किमुच्यते? इक्ष्वाकूणां दुरापेर्थे इत्यत्र अय प्रत्ययान्तशब्दः लोपं कृत्वा बहुवचने प्रयुक्तः अस्ति। मुरारिस्तु आह ऐक्ष्वाकेषु च मैथिलेषु च, अत्र अण प्रत्ययान्तशब्दः लोपं विना प्रयुक्तः अस्ति। अनेन प्रकारेण अत्र अस्मिन् पाठे ऐक्ष्वाक तथा इक्ष्वाकु इति द्वयोः शब्दयोः अण इति प्रत्ययस्य अय इति प्रत्ययस्य सन्दर्भेण च चर्चां कृत्वा बहुवचने तत्र रूपेषु कथं भेदः वर्तते इति सर्वं स्पष्टीकृतमस्ति। अत्रैव भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 49-द्विशततमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 50-द्विशततमः पाठः। प्रणम्य इति शब्दस्य योगे चतुर्थी विभक्तिः कथं समर्थनीया इत्यस्मिन् विषये किञ्चित् स्पष्टीकरोति। तत्र प्र उपसर्गपूर्वकः नम इति धातुः सकर्मकः अस्ति। यम् उद्दिश्य प्रणामः क्रियते तस्य कर्मत्वम्। अतः भक्तः देवं प्रणमति इति प्रयोगः साधुप्रयोगः। एवमेव प्रणम्य इत्यत्रापि सः एव धातुः, सः एव अर्थः, अतः तत्रापि कर्मपदस्य द्वितीया भवति। प्रणम्य शिरसा देवं, देवं प्रणम्य इत्यत्र द्वितीया दृश्यते। सो दिस इज द टिपिकल यूसेज। परन्तु प्र उपसर्गपूर्वकः नम धातुः इत्यस्य योगे कुत्रचित् कर्मपदस्य चतुर्थी विभक्तिः दृश्यते। अंडरस्टैंड दिस, वी आर नॉट सेइंग दिस इज अ संप्रदान। अत्र संप्रदानत्वं नास्ति, अत्र कर्मत्वमेव अस्ति, परन्तु कर्मपदस्य चतुर्थी विभक्तिः दृश्यते। कालिदासेन कुमारसम्भवम् इत्यत्रापि एतादृशः प्रयोगः कृतः अस्ति। प्रणम्य शितिकण्ठाय इति सः तत्र ब्रूते। तत्र मल्लिनाथेन अपि स्वव्याख्याने शितिकण्ठाय शिवाय प्रणम्य इत्येव अर्थः दत्तः अस्ति। So Mallinatha did not even bother to explain this chaturthi. He just says Shitikanthaya. The meaning of that word is Shivaya Pranamya. So when Mallinatha doesn't bother doing anything like this, a simple hint for us is that this is extremely obvious. So this is not any deviation from grammar, or this is not, twisting the sutras. This is not any tricks. This is not sthitasya gatihi chintaniya. There will be a sutram in Ashtadhyayi which will guarantee this kind of usage. अतः तत्र शिवाय प्रणम्य इत्यत्र चतुर्थी विभक्तिः अस्ति। अत्र चतुर्थी विभक्तेः समर्थनं कथं करणीयम्? तर्हि तत्र दुर्घटवृत्तौ, दुर्घटवृत्तिकारेण अस्यैव उदाहरणस्य तत्र निर्देशः कृतः अस्ति। एवं च प्रणम्य शितिकण्ठाय इति कुमारचरितं न घटते। घटते इत्युक्ते सयुक्तिकं न भाति। प्रणम्य शितिकण्ठाय इति कुमारचरितं न घटते। तत्र किमुत्तरं? तत्र तेन समाधानद्वयमुच्यते. He gives two different explanations for this particular behavior. क्रियाग्रहणं कर्तव्यम् इति वा क्रियाग्रहणं कर्तव्यम् इति तत्र प्रथमं समाधानं, प्रणम्य इति विभक्तिरूपकः निपातः नमः पर्यायः वा इति द्वितीयं समाधानम्. Now there is really no reason to give these two different samadhanas, because as I mentioned earlier, this is a standard grammatical usage. We are not doing anything like tricks of the trade or twisting the sutras. Nothing like that is being done. This is a standard grammatical usage. Devaya pranamati iti. Tatra tasya karanam tena dattamasti. Kriyagrahanam kartavyam is the explanation, which I will explain. But that could have been sufficient.
There is no reason to give a second alternate explanation which is pretty weak. परन्तु पश्यामः, तत्र क्रियाग्रहणं कर्तव्यम् इति प्रथमं तेन यत्किमपि उक्तमस्ति, यत्किमपि उच्यते तत् पश्यामः. तत्र तस्य कः अर्थः इति चेत् शिवाय प्रणम्य, शितिकण्ठाय प्रणम्य इत्यत्र अनुकूलयितुम् इति काचित् अन्या क्रिया तत्र अध्याह्रियते. सो वी से शिवाय प्रणम्य इत्युक्ते शिवाय अनुकूलयितुं प्रणम्य. In order to please Shiva, he is doing the action of pranama. Shivaya anukulaytum pranamya. So that anukulaytum is not added in the sentence. केवलं तस्य अध्याहारः क्रियते. अनुकूलयितुं प्रणम्य. इदानीम् अनुकूलयितुम् इत्यस्य शिव इति कर्मपदं भवति. कम् अनुकूलयितुं? शिव इति तत्र कर्मपद शिवम् अनुकूलयितुम् इति तत्र सम्पूर्णं वाक्यं भवति. So the full sentence now will be शिवम् अनुकूलयितुं प्रणम्य. I am purposely using the dvitiya vibhakti over here. शिवम् अनुकूलयितुं प्रणम्य. Now, if we remove the word anukulaytum from this particular statement, there is a sutra which says that as soon as this anukulaytum is removed, the dvitiya of Shivam becomes chaturthi. Kriyarthopapadasya cha karmani sthaninaha iti dvitiyadhyayasya tritiye pade vidyamanam chaturdasham sutram. Let us take a few minutes to understand this particular sutram. Kriyarthopapada ityukte, a word which indicates kriya for another kriya. So pathitum gacchati. Kimartham gacchati? Pathitum gacchati. Samanya rupena tumun iti pratyayah yatra yatra vidhiyate tatra tatra द्वयोः क्रिययोः मध्ये कश्चन सम्बन्धः प्रस्थापितः अस्ति. Does one thing for another thing. So that second action we typically represented by the tumun pratyaya. Pathitum gacchati. अतः आदौ गमनक्रिया. The purpose of that गमनक्रिया is the pathanakriya. It is represented using the tumun pratyaya. This particular context of tumun pratyaya is the only context of this current sutram. तुमुन्नुणबुलौ क्रियायां क्रियार्थायाम इत्यत्र यत् तुमुन् प्रत्ययस्य यः विशेषः सः एव अत्र अस्य सूत्रस्य विषयः इति तत्र काशिकाकारः वदति. अग्रे तेन किं स्पष्टीक्रियते? क्रियार्थोपपदस्य च स्थानिनः अप्रयुज्यमानस्य धातोः. He says, if there is a tumun pratyayanta kriya which is assumed but not present in the sentence. Understand this point carefully. Kriyarthopapadasya cha sthaninaha. There is a valid place for that particular upapada like pathitum and so on, but it is not actually present in the sentence. Aprayujyamana. If there is a sentence in which a tumun pratyayanta word is assumed but not present, then karmani karake, the karma pada of that tumun pratyayanta word goes into chaturthi. सामान्य रूपेण कर्मपदं द्वितीयायां भवेत्, परन्तु सः तुमुन् प्रत्ययान्तः शब्दः यदि वाक्ये नैव वर्तते. So I have explained this on the next part of the slide. यत्र काचित् क्रियार्था क्रिया वर्तते परन्तु तस्याः निर्देशार्थं तुमुन् प्रत्ययान्त शब्दः एव प्रयुक्तः नास्ति, तर्हि तत्र अनुपस्थितस्य तुमुन् प्रत्ययान्त शब्दस्य कर्मपदं चतुर्थी विभक्त्या निर्दिश्यते.
Let us go back to Kashika and understand a few examples. He says द्वितीयापवादः योगः. द्वितीया विभक्तिः वस्तुतः भवेत् कर्मपदमस्ति. सो कर्मणि द्वितीया इत्यनेन द्वितीया भवेत्. तस्याः अपवादत्वेन अत्र चतुर्थी विभक्तिः विधीयते. किम् उदाहरणम्? एधेभ्यः व्रजति. एध means the wooden sticks typically collected from the vanam for fuel. So you cut the sticks and use them as fuel, maybe in the kitchen, maybe in the yajna, whatever. So basically, edha, the wooden sticks, etesham aharanam kartum. To pick, to collect these sticks, somebody roams around the vanam, the jungle. So vrajati ityukte itastatah atati. किमर्थम अटति? एधान आहार्तुम अटति. He wants to bring those sticks, so he roams around. एधान आहार्तुम अटति. अस्मिन् वाक्ये आहार्तुम इति शब्दः वर्तते, अतः एधान इति द्वितीया अस्ति. But as soon as I remove that word आहार्तुम, which is allowed by grammar, if I remove that word ahartum, edhan suddenly goes into chaturthi and becomes edhebhyaha. So now ahartum is not to be used. We just say edhebhyaha vrajati. So edhebhyaha vrajati ityukte edhan ahartum vrajati. Atra न्यासकारेण स्पष्टीकृतमस्ति. एधान आहार्तुम व्रजति इति अर्थः. अनेनैव प्रकारेण पुष्पाणि आहर्तुं व्रजति. You get rid of आहर्तुं, it becomes पुष्पेभ्यः व्रजति. कौमुदीकारेण अपि अत्र उच्यते फलेभ्यः याति, फलानि आहर्तुं याति. So very beautiful rule. If you have a tuman pratyayanta form and there is a karma pada, use a dvitiya. As soon as you remove that tumun pratyayanta form and retain the karma pada, use a chaturthi. Same thing is being used over here. Shivam anukulayitum pranamati. Atra Shivam anukulayitum pranamati ityatra anukulayitum asti iti tatra dvitiya vibhaktihi. If you remove anukulayitum, then it becomes Shivaya pranamati. अनेनैव प्रकारेण अत्र देवाय प्रणमति चतुर्थी विभक्तिः. किमर्थम्? अनुकूलयितुमिति शब्दः नास्ति. यदा अनुकूलयितुमिति शब्दः प्रयुज्यते तत्र देवम् अनुकूलयितुं प्रणमति इति अर्थः. क्रियार्था क्रिया वर्तते, तुमुन् प्रत्ययान्त शब्दः नास्ति. तत्र तुमुन् प्रत्ययान्त शब्दस्य कर्मपदस्य वाक्ये चतुर्थी विभक्तिः भवति इति अत्र आशयः. सिद्धान्तकौमुदीकारेण यत्किमपि अस्य सूत्रस्य व्याख्यानमुक्तं सर्वं पश्यामः. क्रियार्था क्रिया उपपदं यस्य तस्य स्थानिनः अप्रयुज्यमानस्य तुमुन् प्रत्ययन्त word which should legitimately be present over there. स्थानिनः अप्रयुज्यमानस्य तुमुन् प्रत्ययस्य कर्मणि चतुर्थी स्यात्. फलेभ्यः याति, फलानि आहर्तुं याति. अनेनैव प्रकारेण नमस्कुर्मः नृसिंहाय. वस्तुतः नृसिंहं नमस्कुर्मः इति भवेत्, परन्तु नृसिंहाय नमस्कुर्मः इति कथं तत्र चतुर्थी? नृसिंहम् अनुकूलयितुं नमस्कुर्मः. So typically you use the word अनुकूलयितुं. नृसिंहम् अनुकूलयितुं नमस्कुर्मः. स्वयंभुवे अनुकूलयितुं नमस्कुर्मः. अनेन प्रकारेण अत्र चतुर्थी विभक्तिः पाणिनिना एव स्वीकृता, निर्दिष्टा, उक्ता, पाठिता वर्तते. So शिवम् अनुकूलयितुं प्रणम्य is okay. Shivaya pranamya is okay. And obviously Shivam pranamya is also okay. If there is no context of anukulayitum, then you simply say Shivam pranamya. Anena prakarena त्रयाणामपि प्रयोगाणां साधुत्वम् अस्ति. शिवम् प्रणम्य इत्यस्य तु अवश्यं साधुत्वम् अस्ति. There is no question about it. शिवम् अनुकूलयितुं प्रणम्य इत्यस्य अपि साधुत्वम् अस्ति. परन्तु नूतनरूपेण अस्माभिः किं दृष्टं?
शिवाय प्रणम्य इत्यस्य साधुत्वम् अस्ति, तत्र अनुकूलयितुम् इत्यस्य अनुपस्थितिः इत्येव चतुर्थी विभक्तेः कारणम्। इति सर्वः विषयः तत्र दुर्घटवृत्तिकारेण प्रथमे वाक्ये। सो क्रियाग्रहणं कर्तव्यं, दिस् सिंगल सेंटेंस इंक्लूड्स ऑल दिस रीडिंग बिटवीन द लाइन्स। क्रियाग्रहणं कर्तव्यम् इति प्रकारेण उक्तः अस्ति। So this is actually according to the Sutra Patha, and it very much matches the description given in Kashika Kaumudi everywhere. अतः तत्र द्वितीयं किमपि कारणं नैव आवश्यकं, तथापि तेन किञ्चित् दत्तमस्ति। प्रणम्य इति विभक्तिप्रतिरूपकः निपातः नमः पर्यायो वा। किमुच्यते तेन? तत्र द्वितीयं स्पष्टीकरणं तेन दत्तमस्ति। तत्र प्रणम्य इति शब्दः नमः इत्यस्य पर्यायरूपेण स्वीक्रियते इति उक्त्वा नमः इत्यस्य योगे चतुर्थी, अतः प्रणम्य इत्यस्य योगे अपि चतुर्थी, शिवाय प्रणम्य, किमर्थं? शिवाय नमः इति अर्थः इति तत्र तेन अर्थविधानं कृतमस्ति। सो प्रणम्य, ही सेज इट इज एन अव्यय इन द मीनिंग ऑफ नम। प्रणम्य इति निपातः नमः पर्यायः। नाउ दिस आर्ग्युमेंट इज वेरी वीक बिकॉज नमः स्वस्ति स्वाहा अस्मिन् सूत्रे नमः इत्यस्य योगे चतुर्थी उक्ता अस्ति। नमः इत्यस्य अर्थः यस्य शब्दस्य तस्य योगे चतुर्थी उक्ता नास्ति। So first of all, this argument itself is questionable. Why? Namaha will require chaturthi. Words similar to Namaha are not supported in this sutra. Parantu kathanchit tenat uktam asti, iyam yuktihi anyena kenapi kutrachit ukta navartate. So nobody has supported this particular argument. There is no reason to support. There is a clear argument given by Kaumudi, Kashika, Sutrakara himself to support all these arguments. But there is some side discussion that is there in Durghata Vritti, so I presented over here. इदानीं कश्चन अन्यः विषयः अत्र अस्मिन्नेव सन्दर्भे, अत्र अन्तिमम् उदाहरणमस्ति नमस्कुर्मः नृसिंहाय इत्यस्मिन् सन्दर्भे कश्चन अन्यः अपि विषयः अत्र अस्माकं पाठे उक्तः अस्ति। नमस्कुर्मः इति शब्दं पश्यामः। नमस्कुर्मः इत्यत्र नमस् इति अव्ययमस्ति। अस्य अव्ययस्य योगे चतुर्थी विभक्तिः भवति। शिवाय नमः, देवाय नमः, विष्णवे नमः, सर्वैः अपि ज्ञायते। दिस इज कॉल्ड उपपद विभक्ति। Why upapada? Because it is not a vibhakti that is happening because of a कारक। अत्र संप्रदान कारकम् अस्ति, अतः चतुर्थी इति नास्ति। नमस् इति शब्दस्य सामर्थ्यात् चतुर्थी अस्ति। So this is called upapada vibhakti. Any vibhakti, so for example vibhakti because of sah, vibhakti because of vina, vibhakti because of rite, so vishishtanam shabdanam yoge yatra vibhakti vidhanam कृतमस्ति तत्सर्वम् उपपद विभक्ति रूपेण स्वीक्रियते। अतः नमस् इत्यस्य योगे चतुर्थी विभक्तिः उपपद विभक्ति रूपेण भवेत्। केवलं कृ इति धातुः स्वीक्रियते चेत् सः सकर्मकः, अतः तस्य योगे द्वितीया विभक्तिः भवति। कुम्भं करोति इति तत्र उदाहरणं, कटं करोति, चित्रं करोति, सूत्रं करोति, सर्वत्र द्वितीया अस्ति। सो नाउ सी वी हैव अ कॉन्फ्लिक्ट। नमस् इत्यस्य योगे चतुर्थी, कृ इत्यस्य योगे द्वितीया, अतः नमस् प्लस कृ इत्यस्य योगे का विभक्तिः? द्वितीया उत चतुर्थी इति प्रश्नः। सो द सेम क्वेश्चन, precisely same example also has been taken by Nagesha in Paribhashendu Shekhara. So let's see here. Exactly the same example. Namaskaroti, namasyati इत्यत्र सर्वत्र चतुर्थी विभक्ति भवेत् उत द्वितीया विभक्ति भवेत् इत्येव प्रश्नं पृष्ट्वा तस्य उत्तरार्थं नागेशेन इयं परिभाषा पाठ्यते। उपपद विभक्तेः कारक विभक्तिः बलीयसी। कः अर्थः? When there is a conflict between the upapada vibhakti and the karaka vibhakti, the karaka vibhakti always takes precedence. अत्र कृ धातोः योगे कर्मणि द्वितीया इति कारक विभक्तिः अस्ति। When you say kumbham karoti, it deals with the karaka, the kru dhatu itself and the karma karaka. The dvitiya present over here is because of karmatva. So that is a karaka vibhakti. Ataha atra upapada vibhaktehe karaka vibhaktihi baliyasi
इति न्यायेन यत्र उपपदविभक्तिः तथा कारकविभक्तिः एतयोः मध्ये परस्परविरोधः जायते तत्र कारकविभक्तिः एव प्रयोक्तव्या इति नियमं स्वीकृत्य इति निर्णयं स्वीकृत्य देवं नमस्कुर्मः इति प्रयोगः साधुत्वं प्राप्नोति. So technically देवं नमस्कुर्मः is a correct प्रयोग, परन्तु तत्र पूर्वमपि सिद्धान्तकौमुद्याम् अस्माभिः किं दृष्टं? नृसिंहाय नमस्कुर्मः इति चतुर्थी प्रयोगः दृष्टः. अतः बहुषु स्थलेषु यत्र नमश्चकार देवेभ्यः, रावणाय नमस्कुर्याः, शङ्कराय नमस्कुर्मः इति अयं सर्वः प्रयोगः यः दृश्यते, अत्रापि तदेव स्पष्टीकरणम्. क्रियार्थोपपदस्य च कर्मणि स्थानिनः इत्येव सूत्रमुपयुज्य देवाय नमस्करोति इत्युक्ते देवम् अनुकूलयितुं नमस्करोति इति आशयः अस्ति. So this particular discussion was in the context of the same sutram. तत्र नमस्कुर्मः इत्यत्र वस्तुतः द्वितीया भवेत्, तस्य बाधनं कृत्वा चतुर्थी विभक्तिः भवति. यदि अनुकूलयितुम् इत्यस्य सन्दर्भः एव विवक्षा एव मनसि न वर्तते तर्हि देवं नमस्करोति इति साधु. यदि तादृशी विवक्षा वर्तते तर्हि तत्र अनुकूलयितुम् इति शब्दस्य उपस्थितौ द्वितीया, अनुकूलयितुम् इति शब्दस्य अनुपस्थितौ चतुर्थी इति त्रिविधः प्रयोगः सम्भवति. Finally, in almost every class of Bhashapaka, I said that स्थितस्य गतिः चिन्तनीया इति नियमेन अस्य साधुत्वम् अस्ति. So let me take this opportunity and now speak the reverse. अत्र स्थितस्य गतिः चिन्तनीया इति नास्ति. एतादृशाः प्रयोगाः अस्माभिः अपि कर्तुं शक्याः. पाणिनेः सूत्रमेव एतेषां प्रयोगाणां कृते निर्मितमस्ति. अतः अत्र once in a lifetime I get an opportunity to say this in Bhashapaka, स्थितस्य गतिः चिन्तनीयः इति नियमः अत्र नानुसृतः. अनेन प्रकारेण अत्र अस्मिन् पाठे प्रणम्य इति शब्दस्य योगे, तदनन्तरं नमस्कुर्मः इति शब्दस्य योगे द्वितीयः विभक्तिः सम्भवति. तत्र चतुर्थी विभक्तिः अपि कथं साधुत्वं प्राप्नोति इत्यस्मिन् विषये, तथा च अस्य अनुषङ्गेन क्रियार्थोपपदस्य च कर्मणि स्थानिनः इति सूत्रस्य विषये विवेचनं कृतं वर्तते. अत्रैव भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 50-अधिक-200तमः पाठः समाप्तः. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 51-अधिक-200तमः पाठः ग्रामाय गच्छति इति प्रयोगः साधु अस्ति वा इत्यस्मिन् विषये किञ्चित् वदति. So again spoiler alert, there is Panini Sutram which tells this no स्थितस्य गति चिन्तनीया. तत्र गम इति धातुः सकर्मकः अस्ति. गमनस्थलं कर्मत्वेन स्वीक्रियते. देवदत्तः ग्रामं गच्छति, कर्मणि द्वितीया इति सूत्रेण द्वितीया भवति. परन्तु देवदत्तः ग्रामाय गच्छति इति अपि साधु प्रयोगः. I think I have explained this at some earlier point in time also. देवदत्तः ग्रामे गच्छति इति अपि भवति. यत्र कर्मत्वस्य विवक्षा नास्ति तत्र ग्रामे गच्छति इति अपि भवति. परन्तु देवदत्तः ग्रामाय गच्छति इति भवति इति विशेषः. कथमिति चेत् तत्र पुनः द्वितीयाध्यायस्य तृतीये पादे इदं सूत्रं वर्तते. गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि इति सूत्रम्. अनेन सूत्रेण अत्र चतुर्थी विभक्तिः अपि साधुत्वं प्राप्नोति. कः अर्थः अस्य सूत्रस्य? So we have to study this sutram completely and it is very simple sutram. कः अर्थः? गत्यर्थकर्मणि यत्र कश्चन गमनक्रिया वर्तते तत्र तस्याः गमनक्रियायाः यत् कर्मपदं तस्य कर्मपदस्य द्वितीया अपि भवति, चतुर्थी अपि भवति. Specifically for the gamana kriya,
The karma pada can take dvitiya or it can take chaturthi. Karmani dvitiya ityasya ayam apavadaha. But not always. It has two additional clauses. Cheshtayam and anadhvani. Cheshta means motion of the body. Kayikaha vyaparaha. When the gamana kriya happens because of the motion of your body. So now you will ask me, what is the other type of gamana kriya? The other type of gamana kriya is manasika gamanam. I might be staying at one place, but I might be roaming around mentally somewhere else. So tadrishi gamana kriya na svikriyate. See how brilliantly small things have been thought through. So tadrishi yatra manasa gamanam bhavati tadrishi gamana kriya na svikriyate. अपितु चेष्टा इत्युक्ते कायिकः व्यापारः शरीरेण यत्र गमनं भवति. So it need not be physically walking. You can actually use a vehicle also as long as the body is moving. शरीरेण यत्र गमनं भवति तत्र अत्र अस्य सूत्रस्य प्रयोगः क्रियते is one clause. And अनध्वनि मार्गवाचकः शब्दः अध्वा नो चेत् मार्गः पंथाः एतादृशः शब्दः कर्मपदरूपेण न भवेत्. So you should not be using the कर्मपद like a road. मार्ग is one clause. तत्र मार्गं गच्छति इत्येव भवति. तत्र चतुर्थी विभक्ति न भवति. The second clause is you should be physically going, not mentally traveling. एतादृशम् अस्ति चेत् गत्यर्थकधातोः विषये कर्मपदस्य द्वितीया विभक्तिः भवति चतुर्थी विभक्तिः च भवति अध्वभिन्ने. सिद्धान्तकौमुद्याम् अध्वभिन्ने. अध्व इत्युक्ते मार्ग. अध्वा. अध्वभिन्ने गत्यर्थानां कर्मणि एते स्तः इत्युक्ते द्वितीया भवेत् उत चतुर्थी भवेत् चेष्टायां. चेष्टा मीन्स physical movement of the body. अतः यत्र शरीर स्पंदन रूप गमन क्रिया वर्तते शरीर रूपेण गमनं भवति मनोरूपेण न. तत्र मार्ग भिन्नं यत् कर्मपदं तस्य चतुर्थीः अपि भवितुम् अर्हति. द्वितीया is not completely blocked. Optionally chaturthi is given. Dvitiya is also okay. ग्रामं गच्छति ग्रामाय गच्छति उभयथा साधु. झटिति दलकृत्यं पश्यामः. Dalakrutya means we will take each word of the sutram and understand the reason why that word is present in the sutram. So gatyartha karmani iti kimartham. Only gamana kriya is allowed, no other kriya. So pachana kriyayah vishe idam sutram nasti. ओदनं पचति इत्यत्र चतुर्थी विभक्तिः न भवति. गत्यर्थः तत्र नास्ति. अस्मिन् सूत्रे अर्थ इति शब्दः किमर्थं प्रयुक्तः अस्ति? गतौ कर्मणि इति किमर्थं नास्ति? गत्यर्थ इति किमर्थं? तत्र गमनस्य अर्थः अपेक्षितः. कश्चन विशिष्टः धातुः भवेत् इति नावश्यकम्. So any verb in any context, if it means an action of going, that verb is a fitting candidate for this sutram. So gramam yati. Ya means to go. Tatrapi gramaya yati iti prayogah bhavati. Gramam vrajati roams around. Gramaya vrajati iti api prayogah bhavati. एवमेव ग्रामं ग्रामाय वा अटति इति अपि प्रयोगः संभवति. अनेन प्रकारेण गमनार्थकः अपेक्षितः. अतः गत्यर्थ इति उच्यते. तृतीयं चेष्टायाम् इति किमर्थम् उक्तम्? चेष्टा, as I mentioned, motion of one's own body. कायिकः व्यापारः. अतः शरीरस्य गमनं भवति चेदेव इदं सूत्रं मनसा पाटलीपुत्रं गच्छति इत्यत्र चतुर्थी विभक्तिः पाटलीपुत्राय गच्छति इति न भवति. अन्ते अनध्वनि इति उच्यते. अनध्वनि इति किमर्थं? न अध्वनि is anadhvani. The margavachaka word should not be a karmapada. So margam gacchati.
पन्थानं गच्छति, अध्वानं गच्छति, एतादृशेषु स्थलेषु चतुर्थी विभक्तिः न भवति। अस्मिन्नेव सन्दर्भे छात्राय वदति इति प्रयोगस्य साधुत्वमपि अत्र उक्तमस्ति। Now this is actually very trivial topic, परन्तु पाठयामि। वद इति धातोः विषये छात्राय वदति इति प्रयोगः कथं साधुत्वं प्राप्नोति इति चेत् वद धातुः द्विकर्मकः अस्ति। आचार्यः छात्रं धर्मं वदति इति अत्र द्विकर्मकरूपेण प्रयोगः। तत्र धर्मम् इति प्रधानं कर्म कर्तुरीप्सिततमं कर्म इत्यनेन कर्मसंज्ञा भवति। छात्रम् इति गौणं कर्म अकथितं च इत्यनेन तस्य कर्मसंज्ञा भवति, सर्वैः प्रायेण ज्ञायते। अतः अत्र छात्रम् इत्यस्य अकथितं च इत्युक्ते अन्यकारकेण यत्र तस्य निर्देशः न भवति तत्रैव कर्मसंज्ञा भवति। सो सिद्धान्तकौमुदी मेक्स इट क्लियर, अपादानादिभिः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। So first choice is apadana karaka, apadana in the sense one of those. If that apadanadi is not intended, then we use the karma pada. Yatra apadanadi karakasya vivaksha vartate tatra karma samnya na bhavati. Ataha atra acharyaha छात्राय धर्मं वदति इति साधु प्रयोगः। अतः आचार्यः छात्रं धर्मं वदति इति अपि साधु, आचार्यः छात्राय धर्मं वदति इति अपि साधु, आचार्यः छात्राय वदति इति अपि साधु एव। अत्र केवलम् एकः प्रश्नः एव भवितुम् अर्हति, यदि कर्मत्वं न प्रयुज्यते इत्युक्ते यदि अन्यकारकस्य विवक्षा अस्ति तर्हि तत्र संप्रदानमेव किमर्थम्? So we understand that we have an other option, but why sampradana? Why not anything else? So then we have to understand the context and we see that the meaning of the sampradana matches. So sampradanasya vivaksha katham? Vadati iti kriya chhatram uddishya kriyate. So dharma iti tatra mukhyam karma padam. Tat karma padam कम उद्दिश्य कर्मपदत्वं स्वीकरोति इति चेत् छात्रम् उद्दिश्य. So even from the normal context of the sentence चतुर्थी विभक्तिः अवश्यं तत्र साधुत्वं प्राप्नोति. कर्मणायम् अभिप्रैति स संप्रदानम् इत्यत्र वार्तिककारेण क्रिययायम् अभिप्रैति स संप्रदानम् इति वार्तिकमपि पाठितमस्ति. So the क्रिया वदति, तया क्रियया कम अभिप्रैति कम उद्दिश्य कार्यं क्रियते इति चेत् छात्रम् उद्दिश्य कार्यं क्रियते, अतः तत् संप्रदानत्वं स्वीकरोति. अतः अत्र चतुर्थी संप्रदाने इति सूत्रेण चतुर्थी विभक्तिः भवितुम् अर्हति. अनेन प्रकारेण अत्र अस्मिन् पाठे आदौ ग्रामाय गच्छति इत्यत्र चतुर्थी विधानं, तथा च अत्र अग्रे छात्राय वदति इत्यत्र चतुर्थी विधानं कथं पाणिनिसूत्रैः साधुत्वं प्राप्नोति, नो स्थितस्य गतिः चिन्तनीया, पाणिनिसूत्रैः साधुत्वं प्राप्नोति, तत्सर्वं स्पष्टीकृतं वर्तते। अत्रैव भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 150-200तमः पाठः समाप्तः।